नमस्काराः। इदं संसद टीवी। स्वागतं भवतां सर्वेषां। सम्प्रति शब्दस्य समायोजनस्य सामर्थ्यस्य ऊर्जां पश्यन्तां यत् प्रज्ञाचक्षुजनाः कथम् उन्नतिं च प्रगतिं च कर्तुं शक्नोति। प्रस्तोता डॉक्टर प्रसून कुमार मिश्र। मया सह इदानीं वार्तालापं कर्तुं विद्वान् द्वयम् अस्ति। प्रोफेसर दयाल सिंह पवार, एषः महोदयः श्री लाल बहादुर शास्त्री राष्ट्रीय संस्कृत विश्वविद्यालये प्राध्यापक रूपेण कार्यं करोति। सः वैयाकरणः। अनन्तरं सः बहु सम्यक् संस्कृतस्य कविः अस्ति, हिंदी भाषायाः अपि कविः अस्ति। सः संघटनस्य राष्ट्रीय अध्यक्ष रूपेण दायित्वं ग्रहणं कृत्वा इदानीं कार्यं करोति। महोदय, बहु बहु स्वागतम् अत्र। धन्यवादाः। मया सह अन्यः अपि अस्ति महोदयः। सः महोदयः प्रोफेसर भारतेन्दु पाण्डे महोदयः अस्ति। सः देल्ही यूनिवर्सिटीतः अस्ति। देल्ही यूनिवर्सिटी मध्ये एकः संस्कृत विभागः अस्ति। यः विभागः विश्वस्य विशालतम विभागः अस्ति। सः संस्कृतस्य विभागाध्यक्षः अस्ति तत्र। अनन्तरं सः महोदयः सक्षम संघटनस्य टीचर फोरम अस्ति। सक्षम टीचर फोरम तस्य संरक्षण रूपेण कार्यं करोति। अतः महोदयस्य अपि बहु बहु स्वागतम्। धन्यवादाः। प्रणमामि। अग्रे गमनात् पूर्वम् एकवारं परमात्मनं प्रणमामि। मूकं करोति वाचालं पंगुं लंघयते गिरिं यत्कृपातमहं वन्दे परमानंद माधवम्। भवन्तः तो साक्षात् उदाहरणम् एव अस्ति एतस्य श्लोकस्य। अतएव सर्वप्रथम दयाल महोदयेन सह एकवारं सम्भाषणं करोमि। एतस्य श्लोकस्य कथं जनाः इदानीं प्रचलति, एतं स्वीकृत्य प्रचलति। बहु जनाः सन्ति ये दिव्यांग इति, किन्तु सामर्थ्य तेषां भिन्नम् अस्ति। अस्तु, अस्माकं वस्तुतः अस्माकं परम्परा वर्तते। वयं मन्यामहे यत् सर्वेषु जनेषु विपुलं सामर्थ्यं वर्तते। वयं सर्वे परमात्मनः एव अंशभूताः। तस्मात् अस्मासु यत् सामर्थ्यं वर्तते सम्पूर्णे जीवने तस्य उपयोगं वयं न कुर्मः। तस्य कस्यापि लघुनः अंशस्य वयम् उपयोगं कुर्मः। तथा तत् सामर्थ्यं जागर्तु इति धिया मूकं करोति वाचालं पंगुं लंघयते गिरिं यः श्लोकः भवद्भिः उच्चारितः वस्तुतः सत्यमेव वर्तते। परमात्मनः कृपया आत्मनः पुरुषार्थेन वा एषा शक्तिः जागर्ति। अस्य कृते सर्वैः प्रयतनीयं। ये प्रकृतितः ये दृष्टिबाधिताः, मूकाः, ये अन्य प्रकारेण दिव्यांगाः जाताः, तेपि स्वकीयं सामर्थ्यं यदि प्रबोधयन्तु प्रयत्नेन, तर्हि नास्ति किमपि कठिनम् इति मन्यामहे वयम्। सत्यमेव सत्यमेव। भारतेन्दु महोदयः, अन्तःकरणे यथा सामर्थ्यम् अस्ति बहिर्न दृश्यते। श्लोकस्य यत् अहं चिन्तयामि अभिप्रायः एषः है। भवान् वदतु। बहु सम्यगेव श्लोकः भवता प्रस्तुतः। वस्तुतः भवता तु अन्तःसामर्थ्यं मनुष्यस्य यद्वर्तते तस्य किं महत्त्वम् अस्ति इति अनेन श्लोकेन भवन्तः सम्भवतः प्रतिपादयन्ति तन्महत्त्वं। वस्तुतः एवमस्ति यत् सामर्थ्यं मनुष्यस्य बहिः दृश्यमानं भवति तत्तु अल्पीयः एव भवति, किन्तु अभ्यन्तरे भगवता अतीव प्रतिभा तत्र किमपि वैभवं प्रतिभायाः, किमपि सामर्थ्यस्य वैभवं प्रतिजनं भगवता स्थापितं वर्तते। यदि जनः आकारयति तां प्रतिभां, तं प्रतिभाविशेषं, सः किमपि कर्तुं शक्नोति। तत्र
किमपि एतादृशं वस्तु न वर्तते यत् कर्तुं न पार्येत मनुष्येण इति किमपि अत्र श्लोकेन प्रतिपाद्यमानं वर्तते। जनाः उपरिष्टात् पश्यन्ति यत् कस्यचित् अङ्गस्य हानिरस्ति, किन्तु अभ्यन्तरे या पूर्णता राराजते मनुष्ये, सा पूर्णता यदि अभिवन्द्येत, यदि अभिनन्द्येत, तर्हि नूनमेव तस्य सामर्थ्यस्य प्रतिभायाः यत् प्रकाशनं भविष्यति, तेन प्रकाशनेन, तत्रत्येन प्रकाशेन न स जनः केवलम् आलोकितः भवति, प्रकाशितः भवति, प्रत्युत समग्रमेव जगत् तथा भवति इति काचन धीः अत्र उदेति। एकवारम् अहं वदामि, आश्चर्यं वत् पश्यन्तु दर्शकाः कथं संस्कृतं वदति। भवन्तः चिन्तयन्ति यत् एते प्रज्ञाचक्षु, किन्तु पश्यन्तु कथं संस्कृतं वदन्ति। ये संस्कृतस्य प्रति जनाः वदन्ति कठिनम् अस्ति, कठिना भाषा अस्ति, किन्तु तथा नास्ति। कदाचित् जनाः उक्तवन्ते यथा ये अन्येपि जनाः अङ्गसमर्थाः भवन्ति, तेपि भगवत्कृपया एव चलन्ति, तेपि भगवत्कृपया एव वदन्ति, तर्हि अत्र न कश्चन विशेषः वर्तते। अस्तु अस्तु, भवतः महत्ता एतद्। अहं तदेव वदामि, यदा देवभाषा वदन्ति स्म, लोकभाषा कथं भवेत् इति इदानीं तु सम्यक् रूपेण जनाः अवगच्छन्ति। अत एव संस्कृतं सरलभाषा। भवान् अपि वदतु, अभ्यासं करोतु, शुद्धं वदतु, अशुद्धं वदतु, एकवारं यत्नं तु करोतु। हाँ, तो दयाल महोदय, भवान् कथं संस्कृतम् एव पठितवान्? वस्तुतः यथा भवद्भिः उक्तं यद् मयापि कदाचित् लिखितमासीत्, प्रिया सा दैवी वाक् भवतु जनवाणी पुनरियम्। तो तत्कृते यथा भवद्भिः प्रश्नः कृतः, वस्तुतः उत्तराखण्डे अहं जातः। उत्तराखण्डेपि सामान्यरूपेण यदि दृश्येत तर्हि क्षत्रियपरिवारे मम जन्म तत्र आसीत्। परं यदा बाल्ये एव अहं संस्कृतशब्दान् श्रुतवान्, येपि तत्र कर्मकाण्डार्थम् उपस्थिताः भवन्ति स्म, तो तेषां यानि वाक्यानि भवन्ति स्म, तेषां प्रति मम किमपि विलक्षणम् आकर्षणं मयि अनुभूतम्। तेन मम मनसि इदम् आगतं यत् मया इयं काचित् या भाषा वर्तते सा भाषा मया अवश्यमेव गृह्येत। तर्हि तत्कृते शनैः शनैः यदा अहं प्रथमकक्षायाम् आगतः, तदा कवितानां श्लोकानां हिन्दी भाषायां रामचरितमानस इत्यस्य ये पङ्क्तयः सन्ति, तेषां स्मरणम् इति सर्वं तदा जातम्। तदा मम मनसि यदा ते जनाः मार्गदर्शनं कृतवन्तः यत् संस्कृतभाषा काचिदस्ति, तस्य शिक्षणं भवद्भिः करणीयम् इत्यस्य सर्वं मम मनसि आगतम्। अहं प्रारम्भे मम रुचिः गणितविषये आसीत्, परं शनैः शनैः सा सर्वा रुचिः संस्कृतं प्रति आगता। अत एव भवान् व्याकरणं पठितवान्। पाणिनि महोदयः अपि गणितस्य एव छात्रः आसीत्, अनन्तरं संस्कृतं पठितवान्। एवमेव भवितुमर्हति। भारतेन्दु महोदयस्य भवतः संस्कृतस्य यात्रां प्रति वदतु, कथं तत्र तस्मिन् काले यदा भवतः प्रशिक्षणम् आरब्धं, तदा आरम्भ कृत्वा एतावत् पर्यन्तं पुनः देल्ही यूनिवर्सिटी मध्ये आगत्य महती कार्यं कृतवन्तः। वदन्तु। एषा महोदय भगवती संस्कृतवागेव शरणं मम इति एतादृशी काचन स्थितिर्वर्तते मदीया। अहं तु विज्ञानस्य छात्रः आसम्। पूर्वं तु दृष्टिः सम्यक् आसीत्, तर्हि विज्ञानस्य छात्रः आसम्। तर्हि शनैः शनैः तत्र नेत्रयोः दोषः आगतः। तर्हि एवमासीत्, पूर्वं तु यदा विज्ञानस्य छात्रः आसम् तर्हि कश्चन विकल्पः आसीत् यत् तत्र जीवविज्ञानं गृह्णातु विषयत्वेन, अथवा कलां गृह्णातु, अथवा संस्कृतं गृह्णातु। तर्हि मम पितृचरणानाम् एषा इच्छा आसीत्, एषः कश्चन अभिलाषः आसीत् यत् अयं संस्कृतं पठेत्। मया तदा निराकृतं, न संस्कृतं तु मत्कृते कठिनं भविष्यति, अहं न पठिष्यामि। तर्हि शनैः शनैः दृष्टिस्तु गता।
तर्हि विज्ञानस्य अध्ययनं तु अवरुद्धं। तर्हि पराजित्य यदि एवमासीत् कथं मम लोकयात्रा चलिष्यति इति विचारः कृतः, तदा केवलमेषा भगवती संस्कृतभाषा एव मदीयं शरणं भवेत् इति एतादृशी काचन स्थितिः मम पुरस्ताद् उपस्थिता। तर्हि संस्कृतविषयम् आदाय तत्र अग्रे मम शिक्षा प्रारब्धा। तर्हि शनैः शनैः एवम् अभवत्। तर्हि स्नातककक्षासु प्रायशः 10वीं कक्षां यावत् तु विज्ञानस्य छात्रः आसम्। नेत्रयोः दोषः तु आगतः आसीत्, किन्तु अल्पीयानेव दोषः आसीत् तदा यावत्तु। तर्हि अग्रे संस्कृतमेव आदाय अग्रे मम शिक्षा प्रारब्धा, शिक्षा प्रवृत्ता। तर्हि स्नातककक्षयोरपि तत्र नेशनल मेरिट स्कॉलरशिप प्राप्तवान्। राष्ट्रीय या भवति छात्रवृत्तिः ताम् अवाप्य अग्रे पुनः तत्र मेरठ विश्वविद्यालयः आसीत्, तत्र शीर्षण्यं स्थानमपि मया प्राप्तं संस्कृतविषयेण सह। पुनः संस्कृतेन वृत्तिर्लब्धा, न विज्ञानेन। या संस्कृतभाषा एकस्मिन् नहनि मया अस्वीकृता, सा संस्कृतभाषा, सा संस्कृतमाता माम् आलिङ्ग्य स्वकीयं स्तन्यं पाययन्ती माम् अग्रे पुरस्करोति, एषा वर्तते। अहं प्रणन्तुमिच्छामि अनवरतं संस्कृतमातरम्। सम्पूर्णं साहित्यम् अत्रैव अद्य इदानीम् अवतीर्यति। कथं वदति भवतः शब्दः, ओह अद्भुतं। तद् साहित्ये संस्कृतसाहित्यस्य विभागाध्यक्षः यद् वदति तस्य शब्दान् संस्कृतविभागस्य पृथक् न भवति, संस्कृतविभागाध्यक्षः यदा वदति। तत्र 9 विषयेषु, संस्कृतस्य 9 विषयेषु विशेषज्ञता अस्ति। तत्र अस्तु, 9 स्पेशलाइजेशन्स् न, 9 विषयेषु विशेषज्ञता, वेद व्याकरण साहित्य दर्शनादि विषयेषु। तो पृथक् पृथक् विभागाध्यक्षाः न भवन्ति। तत्र एकः साहित्य संबंधी एकः श्लोकः अस्ति, बहु प्रचलितः अस्ति, बहु सम्यक् अस्ति। एकवारं वदति चेत् तस्य व्याख्यामपि करोति चेत् बहु उत्तमं भवति। कः साहित्य यत् अन्तिमपादः अस्ति, कान्ता संमित तयोपदेश। काव्यं यशसेऽर्थकृते व्यवहारविदे शिवेतरक्षतये सद्यपर निर्वृतये कान्ता संमित तयोपदेश युजे। तो तर्हि संभवतः अंतिमं पदं, अंतिमं पदं प्रधानं। कान्ता संमित उपदेश किमर्थं? पितुः सम्मित उपदेशं, पिता सम्यक् उपदेशं भवतु, माता सम्मित उपदेशं भवतु, कान्ता एव किमर्थं? पत्नी एव किमर्थं? न पत्नी न कान्ता। पत्नी तु अकान्तापि भवितुं शक्यते। एवम् अस्ति। तर्हि एषा स्थितिः अस्ति। अत्र केवलम् एतदेव पदं महत्वाधायी न वर्तते, प्रत्येकमेव पदं मूल्यवद् वर्तते इति अहम् अत्र साहित्यविषयस्य छात्रत्वेन वच्मि। तर्हि कान्ता संमित तयोपदेशयुजे। वस्तुतः मनुष्यजीवने उपदेशानां भवति आवश्यकता। उपदेशाः तत्र सुलभापि वर्तन्ते, परन्तु तैरुपदेशैः कार्यं न भवति। तत्र अचौर्यं भवेत्, सत्यवादनं भवेत् इति एतदर्थं तत्र बहवः उपदेशाः वर्तन्ते, न वा? भित्तिषु टङ्किताः वर्तन्ते, श्लोकाः, वाक्यानि भवन्ति तत्र, न? किन्तु स्थितौ परिवर्तनं न भवति। परन्तु स एव उपदेशः यदि काव्यवाचा दीयेत, तर्हि स उपदेशः किं करोति? न केवलं जनस्य हृदये प्रविशति, प्रविश्य तत्रैव अवतिष्ठते। न केवलम् अवतिष्ठते, जनं परिवर्तयति। कथमेवं भवति? पश्यतु, तत्र उपदेशानां त्रिप्रकारता वर्तते। एकः उपदेशः भवति शास्त्राणाम् उपदेशः, स भवति प्रभुसम्मितः। प्रभुसम्मितः उपदेशः भवति, स्वामिसदृशः भवति। अपरः भवति पुराणादीनाम् उपदेशः यः अस्ति, सुहृत्सम्मितः वर्तते, न वा? परन्तु काव्यमाध्यमेन यः उपदेशः दीयते, स उपदेशः भवति कान्तासम्मिततया स उपदेशः प्रदीयमानः भवति। यतः प्रभुसम्मिते उपदेशे, सुहृत्सम्मिते उपदेशे एवं नावधीयते यज्जनः शृणोति, जनः अत्र आकृष्टः भवति वा न वा, परन्तु
कान्ता संमिततया यः उपदेशः दीयते तत्र कान्ता किं करोति? पत्नी न, कान्ता किमर्थं? एतद् आवश्यकं न वर्तते, पत्नी कान्तापि भवेत्। कान्ता संमिततयोपदेश युजे कथमस्ति? कान्ता पूर्वं किं करोति? कान्ता पूर्वं जनम् आकर्षति, पश्चात् कथयति एवं एवं करणीयमस्ति, पूर्वं न कथयति। एतेन कान्ता संमितेन काव्योपदेशेन, काव्यमाध्यमेन प्राप्तेन उपदेशेन जनः परिवर्तितः भवति। कथं परिवर्तितः भवति? पश्यन्तु भवन्तः, तत्र उपदेशाः दीयन्ते, किमपि न भवति, मनागपि परिवर्तनं न भवति, किन्तु एकं नाटकं वीक्ष्य कश्चन बालकः मोहनः महात्मा जायते, महात्मा गान्धी जायते। एषा शक्तिर्वर्तते कान्ता संमिततयोपदेशस्य, काव्यगतस्य। एषा शक्तिर्वर्तते, विपुला शक्तिर्वर्तते, यस्याः शक्तेः वस्तुतः पारं प्राप्तुं नैव शक्यते। एषा स्थितिर्वर्तते। वाह, साहित्यस्य तथैव सौन्दर्यः। महावीर प्रसाद महोदयः एकवारम् उक्तवान् इति, साहित्यः एव समाजस्य दर्पणः। दयाल महोदयः साहित्ये कथं कथं शब्दाः सन्ति यत् सम्पूर्ण समाजं मार्जयित्वा पुनः सम्यक् प्रभावं तत्र भवति तेषाम्। अहं पश्यामि यत् शब्दस्य पूर्वम्, इतः पूर्वं कथं शब्दाः आसन्। विकलांग, अन्यान्य शब्द यथा वयम् इदानीं वक्तुं न इच्छते, किन्तु इदानीं शब्दः एकः आगच्छति, दिव्याङ्ग। शब्दस्य सामर्थ्यः अस्ति, यत् अन्तःकरणे यथा सामर्थ्यं भवति तथा बहिरपि आगच्छेयुः। दिव्यांग संबंधी सर्वकारस्य बहु योजना चलति। सक्षम अपि एक संगठनं, सक्षम संगठनेन सह भवान् कार्यं करोति। अतः एतस्य उद्देश्यः कः, कथं कार्यं करोति, कीदृशः आयामः एतस्य एकवारं जनानां वेदितव्यम्। यथा भवद्भिः दिव्यांग विषयिणी चर्चा कृता, सर्वप्रथमं तु अहम् इदमेव वक्तुम् इच्छामि यद् यतोहि शब्द वर्तते, वयं वैयाकरणाः, तस्मात् शब्दं ब्रह्म मन्यामहे वयं, तो शब्दस्य प्रभावः समाजे भवति इति वयं मन्यामहे। सम्प्रति सक्षम विषयिणी चर्चा, वस्तुतः सक्षम वर्तते समदृष्टि क्षमता विकास अनुसंधान मंडल। तो सक्षम इति अस्माकं संघटनस्य सम्पूर्णं नाम इदं वर्तते। इदम् अखिल भारतीयं संघटनं वर्तते। वस्तुतः समदृष्टि इदं दार्शनिकं पदं वक्तुं कथयितुं शक्यते। समदृष्टिः न केवलं जनानाम् अस्माकं कृते समदृष्टिः भवतु, अस्माकमपि आत्मानं प्रति इन्फीरियरिटी मा भूत्, वयं हीनभावनाग्रस्ताः मा भूम इत्यस्य कृते अस्माकमपि यथा अन्ये जनाः सन्ति तथैव वयमपि वर्तामहे इति दृष्ट्वा समदृष्टिः इति शब्दः तत्र प्रयुज्यते। क्षमता विकासः, तस्य कृते क्षमतायाः विकासस्य आवश्यकता भवति। तो क्षमता, याः क्षमताः सर्वेषु गुप्ताः सुप्ताः सन्ति, तासां क्षमतानां जागरणं दिव्यांगजनेषु कथं स्यात् इत्यस्य कृते अनुसन्धानानि करणीयानि इत्यस्य कृते अस्माकं अनुसन्धानमण्डल इत्यपि अपरं अस्माकं संघटनस्य अग्रिम नाम्नः खण्डं वर्तते। एवं वस्तुतः अस्माकम् इतः पूर्वं संघटनम् आसीत् अखिल दृष्टिहीन कल्याण संघ। स संघः केवलं दृष्टिबाधित जनानां कृते एव कार्यं करोति स्म, परं शनैः शनैः इदं मनसि आगतं सर्वेषां यत् केवलम् अस्माकम् इयम् एव सीमा मा भूत् इत्यस्य कृते अस्माभिः सर्वैः मिलित्वा नागपुरे मई मासस्य जून मासस्य 20 तिथौ नाम तत्र
अष्टोत्तर 2000तमे वर्षे 2008 तो तस्मिन् वर्षे इदं संघटनं विरचितम्। वस्तुतः शनैः शनैः अस्मिन् संघटने भूयान् परिष्कारो जातः। प्रथमं तत्र अस्माकम् 8 प्रकोष्ठाः, भवता अस्य उद्देश्यमपि पृष्टं, तद्विषये वक्तुम् इच्छामः यत् वस्तुतः यथा सम्पूर्णः समाजो वर्तते, वयं मन्यामहे यत् दिव्यांगजनानां सर्वविधं विकासं विना राष्ट्रस्य विकासं नैव वयं कर्तुं शक्नुमः। इदं राष्ट्रं विश्वगुरुर्भूयादिति अस्माकं दृष्टिर्वर्तते। तो विश्वगुरुः भवतु, विश्वशक्तिर्भवतु इत्यस्य कृते सर्वेषां जनानां तत्र साहाय्यम् अपेक्षते। तत्र दिव्यांगजनानां कथं साहाय्यं भवेत्, ते कथं सहभागिनः भवेयुः प्रगतौ राष्ट्रस्य, तत्कृते तेषां विकासस्य कृते यद् वातावरणं स्यात्, तस्य वातावरणस्य निर्माणार्थं अनुकूलं वातावरणं निर्मीयेत इत्यस्य कृते संघटनस्य अस्माकं निर्माणं जातम्। संघटनस्य निर्माणस्य इतिहासः वा, अनन्तरं सर्वकारस्य योजना, संघटनस्य योजना, संघर्षस्य विस्तार कर्तुं योजना, एतत् सर्वमपि एकवारं वक्तव्यम्। अस्य कृते वयं वस्तुतः अस्य विस्तारस्य कृते एव जनजागरणस्य कृते एव वयं मन्ये प्रतिसप्ताहं प्रवासमपि कुर्मः। सम्पूर्णे देशे प्रवासः अस्माकं भवति। वस्तुतः अद्यावधि अस्माकं 7 प्रकोष्ठाः सन्ति। वस्तुतः 21 विद्धाः तत्र दिव्यांगता वर्तते। अस्माकं आरपीडी एक्ट यद् वर्तते, 16तमे वर्षे अस्याः शताब्द्याः 2016 तमे वर्षे आरपीडी एक्ट इदं दिव्यांगजन यत् विधेयकं पारितं जातं, तदा प्रभृति तत्र इतः पूर्वं 7 विधाः दिव्यांगताः स्वीकृताः आसन्। सम्प्रति 21 दिव्यांगता स्वीकृता। तो तस्य कृते अस्माभिः 7 प्रकोष्ठाः निर्मिताः। यथा दृष्टिबाधितानां कृते दृष्टिप्रकोष्ठः, श्रवणबाधितानां कृते अपि अयम् अपरः प्रकोष्ठः, बुद्धिबाधितजनानां कृते तथैव अन्ये दृष्टिबाधित, बुद्धिबाधित, अस्थिबाधित इत्येते मन्ये 7 प्रकोष्ठाः विविधा। तेषु 7 प्रकोष्ठेषु 21 या विकलांगता दिव्यांगता वर्तते, सा तत्र समाविष्टा जाता। वस्तुतः एषां विकासाय अस्माभिः 7 आयामाः अपि स्वीकृताः, यथा क्रीडा, कला, युवा, महिला, एतत् सर्वं वा। तो प्रत्येकं विभागस्य अथवा प्रत्येकं दिव्यांगतायाः प्रकोष्ठस्य विकासाय, यथा दृष्टिबाधितः वर्तते तो स कलावान् अपि भवतु, क्रीडावान् अपि भवतु, तो तेषां विकासाय ये यस्मिन् क्षेत्रे गन्तुम् अर्हन्ति दिव्यांगजनाः, तेषां विकासाय तत्र आयामाः अपि अस्माभिः प्रकल्पिताः। भारतेन्दु महोदय, एकवारं भारतेन्दु महोदयेन सह अपि सम्भाषणं कुर्मः। सक्षम टीचर फोरम एतस्य भवन्तः संरक्षकाः, कथं कार्यं भवति, किं कार्यं भवति, जनाः कथम् अत्र आगन्तुं शक्नोति? सम्यक् अस्ति। एवमस्ति, अत्र सद्यः एव सक्षमस्य आयामानां चर्चा कृता। तत्र क्रीडायामः अत्र संसत् टीवी इत्यनेन अत्र अभिनन्दनं चिकीर्षामि। अत्र वर्तते दृष्टिबाधित दृष्टिदिव्यांग महिला क्रिकेट चषकस्य इदानीं विजेतृदलं भारतीयं वर्तते। सद्यैव प्रधानमन्त्रिणा सह तस्य दलस्य मेलनम् आसीत् सद्यैव। तो ताः महिलाः याः तत्र दिव्यांगाः आसन्, ताः तत्र विश्वचषकं जितवत्यः। सद्य एव प्रायशः सप्ताहः भवति सम्भवतः।
हाँ, भारतं प्रत्यावृत्ताः ताः महिला प्रधानमन्त्रिणा सह। तो तर्हि तासाम् अभिनन्दनमत्र अस्माभिः क्रियते, आवाभ्याम् उभाभ्यां क्रियते, अस्माकं सङ्घटनेनापि क्रियते इति एतादृशी एका इच्छा आसीत् यत् अत्र व्यक्ता भवेत्। अस्तु, पुनः यथा भवता उल्लेखः कृतः सक्षम इत्यस्याः संस्थायाः अङ्गभूतः शिक्षकमञ्चः वर्तते। तत्रापि वस्तुतः यः आधारभूतं कर्म वर्तते तत् तथैव वर्तते। वस्तुतः यः शिक्षकः भवति तदर्थमपि किमस्ति, सर्वाणि आह्वानानि समाप्तानि भवन्तु इति न भवति समाजे। तर्हि तेषां जनानां ये अध्यापकत्वेनापि आत्मानं प्रमाणितवन्तः तेषामपि भवन्ति विशिष्टाः समस्याः। तर्हि ताः समस्याः कीदृश्यः भवन्ति, ताः समस्याः अध्येतुं, ताः समस्याः समाधातुम् एषः कश्चन उपक्रमः अस्मिन्नेव वर्षे प्रारब्धः। पुनश्च शिक्षकाणां कृतेपि कीदृशः क्षमताविशेषस्य विकासः अपेक्ष्यते इति एतदर्थमपि अयं मञ्चः विचारयिष्यति, आचरिष्यति इति एतादृशः कश्चन सङ्कल्पः अस्मदीयः वर्तते। एवमेव वक्तव्यमस्ति। अस्तु अस्तु, एकवारम् अहं दयाल महोदयस्य पार्श्वे पुनः एकवारम् आगमिष्यामि। यत् आयामः वर्तते, तो कोऽपि जनाः, केऽपि जनाः सुदूरग्रामीण जनाः ये यदि इच्छन्ति तत् प्रमाणपत्र कथं लभ्यते, पुनश्च सक्षमतः अथवा सर्वकारस्य योजनायाः लाभः कथं प्राप्नुयामः इति यदि चिन्तयति चेत् भवन्तः कीदृशः सूचना अथवा सन्देशः भवति? वस्तुतः अस्माकम् अयं प्रयासः वर्तते यत् प्रत्येकं जनपदे अस्माकं सङ्घटनं स्यात्। सम्प्रति वयं यतोहि देशे प्रायशः 750 जनपदाः वर्तन्ते। तेषु अस्माकं या गतिः अस्ति सा मन्ये 103 यावत् वयं गताः। तत्र वयं प्रयतामहे यत् अस्माकम् इदं सङ्घटनस्य कश्चन वर्तते, काचन परम्परा वर्तते कि एकस्मिन् वर्षे वयं जनपदाधिवेशनं कुर्मः, जिलाधिवेशनं, अपरस्मिन् प्रान्ताधिवेशनं, तृतीये वर्षे राष्ट्रीयाधिवेशनं वयं कुर्मः। तो यथा भवतां प्रश्नः वर्तते, तो वयं प्रयत्नं कुर्मः यत् प्रत्येकं जनपदे अस्माकं गतिः स्यात्। यतोहि कश्चन ग्रामीणो जनः यदि प्रमाणपत्रं निर्मापयितुम् इच्छति तो तत्कृते अस्माभिः शिबिराणि अपि आयोज्यन्ते समये समये सक्षम संघटनस्य। अस्तु अस्तु, बहु उत्तमं बहु उत्तमम्। अस्माकं समयः तु सीमा अस्ति। अहं वदामि यत् कथं शरीरमेव खलु धर्मसाधनं, भाषा एव खलु सर्वसाधनं, संस्कृतमेव खलु विश्वसाधनं। भवन्तः कथं द्वयमपि संस्कृतं बहु सम्यक् वदति, विषयस्य ज्ञानमपि बहु सम्यक् अस्ति। सामान्यतः जनाः वदन्ति चेत् प्रज्ञाचक्षुजनाः, दृष्टिबाधितजनाः कथं पठति, किन्तु एते द्वे प्रोफेसर् स्तः। लाल बहादुर राष्ट्रीय संस्कृत विश्वविद्यालय दयाल महोदयः, एषः महोदयः देल्ही विश्वविद्यालयः। किन्तु एकवारं दयाल महोदयेन सह वार्तां करोमि यत् किञ्चित् काव्यरूपेण भवतः एक लघु प्रस्तुति। एकं पद्यं मया कदाचित् निर्मितमासीत् चायचषकम् अधिकृत्य। यदा अहम् अत्र आगतः तो भवद्भिः चायप्रबन्धः कृतः अस्माकं कृते। अहम् अत्यन्तमेव प्रमुदितो जातः। तो अहं कथयामि कि भवन्तोऽपि शृण्वन्तु दत्तावधाना इमं चायपाने ममोत्कर्ष निकषं न यात्येव क्लान्तिर्लभेनैव शान्तिर्न गृह्णामि यावज्ज्वलच्चायचषकम् अहं चायपानं कदाचिच्च व्यसनं सुखस्यैव मन्ये कदाचिन्निधानं
प्रबुद्धे प्रभाते च शयनेऽपि रात्रौ लभे चाय चषकं भवेत् चायपानम्। वाह, अद्भुतम् अद्भुतम् अद्भुतम्। एकं तत्र अस्ति, बहुक्तेन किं तन्मदेको विचारः द्वितीयं गृहं चायशालां हि मन्ये। बहुक्तेन किं तन्मदेको विचारः द्वितीयं गृहं चायशालां हि मन्ये। सुगोष्ठीषु धन्या प्रिया चाय गोष्ठी विना चाय पानम तु गोष्ठीम न मन्ये। और किमाधृत्य जीवन्ति ये जीवलोके प्रियं नास्ति येषामिदं चाय पानम। प्रबुद्धे प्रभाते च शयनेऽपि रात्रौ लभे चाय चषकं भवेत् चाय पानम। अद्भुतम् अद्भुतम्। दिनकर महोदयेन उक्तम् एकवारं रश्मिरथौ, समझे कौन रहस्य प्रकृति का बड़ा अनोखा हाल, गुदड़ी में चुन चुन कर रखती बड़े कीमती लाल। तो अन्तः एकवारं दिव्यांग जनानां कृते एक लघु सन्देशः दयाल महोदयः लघु सन्देशः बहु संक्षिप्त रूपेण। दिव्यांग जनानां कृते अयमेव सन्देशो वर्तते यत् यथा भवन्तः सम्यक् सम्प्रति वर्तन्ते स भगवतः भवतां कृते उपहारः। और यथा भवन्तः भवितुमिच्छन्ति या भविष्यन्ति तद् भवताम् ईश्वरस्य कृते उपहारः भविष्यति। तस्मात् इदं जीवनं साधयन्तु और सर्वाः तर्जनाः स्वीकृत्य अग्रमेव निरन्तरम् अग्रेसराः भवन्तु इत्येव मम सन्देशः। भारतुन्दे महोदय, भवान् अपि। आत्मनि परमात्मनि च शाश्वतः विश्वासः क्रियताम्, केवलम् एतावदेव। विद्वांसः अत्र आगच्छन्ति, आगतवन्तः, मम बहु बहु सन्तोषः। भवतः द्वयों कृते बहु बहु धन्यवादः। अस्मिन् कार्यक्रमे एतावदेव। नमस्काराः, पुनर्मिलामः।